यक्षविद्याधरोरगैः सेव्यमानं सदा चारु कोटिसूर्यः समप्रभम् ध्यायेन्नारायणं देवं चतुर्वर्गफलप्रदम् जय कृष्ण जगन्नाथ जय सर्वाधिनायकः जय शेष जगद्वन्द्य पादाम्भोजनमोऽस्तु ते। युधिष्ठिरोवाच यस्य प्रसादात् तु सर्वं यस्तु विष्णुपरायणः यस्तु धाता विधाता च यस्य सत्यं परो भवेत् यस्य मायामयं जालं त्रैलोक्यं सचराचरम् मर्त्यांश्च मृगतृष्णायां भ्रामयत्यपि केवलम् नमाम्यहं जगत्प्रीत्या नामानि च जगत्पतिम् बृहत्या कथितं यच्च तन्मे कथय साम्प्रतम् भीष्म उवाच युधिष्ठिर महाबाहो कथयामि शृणुष्व मे जगन्नाथस्य नामानि पवित्राणि शुभानि च मायया यस्य संसारो व्यापृतः सचराचरः यस्य प्रसादाच्च ब्रह्माणां सृष्ट्वा पाति च सर्वदा ब्रह्मादि दश दिक्पालान् माया विमोहितान् खलु यस्य चेष्टावरोहश्च ब्रह्माण्डखण्डगोचरः दया वा ममता यस्य सर्वभूतेषु सर्वगः सत्यधर्मविभूषस्य जगन्नाथस्य सर्वतः कथयामि सहस्राणि नामानि तव चानघ विनियोगः ओमस्य श्रीमातृका मन्त्रस्य श्रीवेदव्यासो ऋषिः अनुष्ठुप् छन्दः श्रीजगन्नाथो देवता भगवतः श्रीजगन्नाथस्य प्रीत्यर्थे सहस्रनाम पाठने विनियोगः ध्यानम् नीलाद्रौ शङ्खमध्ये शतदलकमले रत्नसिंहासनस्थम् सर्वालङ्कारयुक्तं नवघनरुचिरं संयुतं चाग्रजेन भद्राया वामभागे रथचरणयुतं ब्रह्मरुद्रेन्द्रवन्द्यं वेदानां सारम् ईशं स्वजनपरिवृतं ब्रह्मदारु स्मरामि।